ओम श्री साईराम। सदाशिवसमारंभां शंकराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्परां। नमस्सर्वेभ्यः। अद्य मया वेदान्तसारदृष्ट्या जीवन्मुक्तस्य लक्षणम् इति विषयः प्रस्तूयते। वेदान्तदर्शने विशेषतः वेदान्तसारे जीवन्मुक्तिः इति अत्यन्तं गम्भीरं तत्त्वं निरूपितं दृश्यते। जीवन्मुक्तः सः पुरुषः यः जीवन्नेव संसारबन्धनात् मुक्तः भवति। सः न केवलं तत्त्वतः ब्रह्मविद् भवति, किन्तु तस्य ज्ञानं स्थिरम् अपरोक्षं च भवति। वेदान्तसारे उक्तं तत्त्वज्ञानोत्पन्ना आशयदोषक्षये सति त्रिविधकर्मनाशे सति देहधारणापर्यन्तं ब्रह्मणि स्थितिः जीवन्मुक्तिः इति। तात्पर्यं यत् ज्ञानजन्येन वासनाक्षयेन सह सञ्चितकर्मणां च आगामिकर्मणां च नाशेन ज्ञानी पुरुषः केवलं प्रारब्धकर्मवशात् शरीरं धारयन् ब्रह्मभावे एव स्थितः भवति। एवं स्थितस्य जीवन्मुक्तस्य प्रथमं लक्षणमस्ति तत्त्वज्ञाननिष्ठा। सः निरन्तरम् आत्मनि ब्रह्मणि च स्थितः भवति। तस्य चिन्तनम् अहं ब्रह्मास्मि, नाहं देहः, न मनः, न बुद्धिः, किन्तु शुद्धचैतन्यरूपः आत्मा इत्येवं भवति। द्वितीयलक्षणं वासनाक्षयः। ज्ञानस्य प्रारम्भेऽपि यदि वासनाः अवशिष्टाः स्युः तर्हि ताः शनैः शनैः क्षीयन्ते। यदा समग्राः वासनाः नश्यन्ति तदा जीवन्मुक्तः निष्कलुषचित्तः निर्मलप्रज्ञः च भवति। तृतीयलक्षणं मनोनाशः। ज्ञानेन मनसः बन्धकशक्तिः नश्यति। मनः दृश्यते इव, किन्तु तस्य बन्धनं न भवति। यथा दग्धसूत्रस्य न उपयोगः तथैव जीवन्मुक्तस्य मनः न बाधकं भवति। चतुर्थं लक्षणं कर्मनाशः। तत्त्वज्ञानात् सञ्चितकर्म आगामिकर्म च नश्यतः। प्रारब्धं तु केवलं देहपातपर्यन्तं भवति, जीवन्मुक्तं न बध्नाति। एतेषां तत्त्वलक्षणानां सह व्यवहारतः अपि जीवन्मुक्तः विशिष्टः दृश्यते। सः समदर्शी, रागद्वेषशून्यः, अहङ्काररहितः च भवति। न किञ्चन अपि तस्य दुःखहेतुः भवति। सः सर्वत्र ब्रह्मैव पश्यति, नान्यं किञ्चित् भावयति। आत्मनः पूर्णत्वे निष्ठां प्राप्त्वा सः न कञ्चन भयं, न स्पृहं, न क्रोधं च अनुभवति। एवम् एकस्मिन् जीवन्मुक्ते ब्रह्मसाक्षात्कारः केवलं ज्ञानरूपेण न, अपि तु जीवनप्रवृत्तौ अपि प्रकाशितः भवति। इत्युक्त्वा विरमामि।